Please like and subscribe Tanisha's Classics and press the bell icon. अथ श्रीसप्तमुखी हनुमत्कवचम्। श्रीगणेशाय नमः। ॐ अस्य श्रीसप्तमुखी वीरहनुमत्कवचस्तोत्रमन्त्रस्य नारद ऋषिः, अनुष्टुप्छन्दः, श्रीसप्तमुखी कपिः, परमात्मा देवता, रां बीजं, ह्रीं शक्तिः, रूं कीलकं, मम सर्वाभीष्टसिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। वन्दे वानरसिंहसर्परिपु वाराहाश्वगोमानुषैर्युक्तं सप्तमुखैकरैर्द्रुमगिरिं चक्रं गदां खेटकं खट्वाङ्गं हलमङ्कुशं फणिसुधा कुम्भौ शराब्जाभयान् शूलं सप्तशिखं दधानममरै सेव्यं कपिं कामदम्। ब्रह्म उवाच। सप्तशीर्ष्ण प्रवक्ष्यामि कवचं सर्वसिद्धिदं जप्त्वा हनुमतो नित्यं सर्वपापैः प्रमुच्यते। सप्तस्वर्गपतिः पायाच्छिखा मे मारुतात्मजः सप्तमूर्धा शिरो व्यान्मे सप्तार्चिर्भालदेशकम् त्रिसप्तनेत्रो नेत्रे व्यात् सप्तस्वर्गतिश्रुति नासां सप्तपदार्थो व्यान्मुखं सप्तमुखोऽवतु सप्तजिह्वस्तु रसनां रदान् सप्तहयोऽवतु सप्तछन्दो हरिः पातु कण्ठं बाहुगिरिस्थितः करौ चतुर्दशकरो भूधरो व्यान्ममाङ्गुलिः सप्तर्षि ध्यातो हृदयमुदरं कुक्षिसागरः सप्तद्वीपपतिश्चित्तं सप्तव्याहृतिरूपवान् कटिं मे सप्तसंस्थार्थदायकः सत्थिनी मम सप्तग्रहस्वरूपी मे जानुनी जङ्घयोस्तथा सप्तधान्यप्रियपादौ सप्तपातालधारकः पशुं धनं च धान्यं च लक्ष्मीं लक्ष्मीप्रदोऽवतु दारान् पुत्रांश्च कन्याश्च कुटुम्बं विश्वपालकः अनुक्तस्थानमपि मे पायाद्वायुसुतः सदा चौरेभ्यो व्यालदंष्ट्रिभ्यः शृङ्गीभ्यो भूतराक्षसात् दैत्येभ्योऽप्यथ यक्षेभ्यो ब्रह्मराक्षसजाद्भयात् दंष्ट्राकरालवदनो हनुमान् मा सदावतु परशस्त्रमन्त्रतन्त्रयन्त्राग्निजलविद्युतः रुद्रांशु शत्रुसङ्ग्रामात् सर्वावस्थासु सर्वभृत्। ॐ नमो भगवते सप्तवदनाय आद्यकपिमुखाय वीरहनुमते सर्वशत्रुसंहारणाय। ठं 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 ठं। ॐ नमः स्वाहा। ॐ नमो भगवते सप्तवदनाय द्वितीयनारसिंहास्याय अत्युग्रतेजो वपुषे भीषणाय भयनाशनाय हं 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 हं। ॐ नमः स्वाहा। ॐ नमो भगवते सप्तवदनाय तृतीयगरुडवक्त्राय वज्रदंष्ट्राय महाबलाय सर्वरोगविनाशाय मं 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 मं। ॐ नमः स्वाहा। ॐ नमो भगवते सप्तवदनाय चतुर्थक्रोडतुण्डाय सौमित्रीरक्षकाय पुत्राद्यभिवृद्धिकराय लं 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 लं। ॐ नमः स्वाहा। ॐ नमो भगवते सप्तवदनाय पञ्चमाश्ववदनाय रुद्रमूर्तये सर्ववशीकरणाय सर्वनिगमस्वरूपाय रुं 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 रुं। ॐ नमः स्वाहा। ॐ नमो भगवते सप्तवदनाय षष्ठगोमुखाय सूर्यस्वरूपाय सर्वरोगहराय मुक्तिदात्रे ॐ ॐ ॐ ॐ ॐ ॐ ॐ। ॐ नमः स्वाहा। ॐ नमो भगवते सप्तवदनाय सप्तममानुषमुखाय रुद्रावताराय अञ्जनासुताय सकलदिग्यशो विस्तारकाय वज्रदेहाय सुग्रीवसाह्यकराय उदधिलङ्घनाय सीताशुद्धिकराय लङ्कादहनाय। अनेकराक्षसान्तकाय रामानन्ददायकाय अनेकपर्वतोत्पाटकाय सेतुबन्धकाय कपिसैन्यनायकाय रावणान्तकाय ब्रह्मचर्याश्रमीने कौपिनब्रह्मसूत्रधारकाय रामहृदयाय सर्वदुष्टग्रहनिवारणाय शाकिनी डाकिनी वेताल ब्रह्मराक्षस भैरवग्रह यक्षग्रह पिशाचग्रह ब्रह्मग्रह क्षत्रियग्रह वैश्यग्रह शूद्रग्रहान्त्यजग्रह म्लेच्छग्रह सर्पग्रहोच्चाटकाय मम सर्वकार्यसाधकाय सर्वशत्रुसंहारकाय सिंहव्याघ्रादिदुष्टसत्त्वाकर्षकायै काहिकादिविविधज्वरच्छेदकाय परयन्त्रमन्त्रतन्त्रनाशकाय सर्वव्याधिनिक्रन्तकाय सर्पादिसर्वस्थावरजङ्गमविषयस्तम्भनकराय सर्वराजभयचोरभयाग्निभयप्रशमनाय आध्यात्मिका अधिदैविक अधिभौतिकतापत्रयनिवारणाय सर्वविद्या सर्वसम्पत् सर्वपुरुषार्थदायकाय असाध्यकार्यसाधकाय सर्ववरप्रदाय सर्वाभीष्टकराय ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः ॐ नमः स्वाहा। य इदं कवचं नित्यसप्ताहस्य हनुमतः त्रिसन्ध्यं जपते नित्यं सर्वशत्रुविनाशनं पुत्रपौत्रप्रदं सर्वं सम्प्रदाज्यप्रदं परं सर्वरोगहरं चायुर्कीर्तिदं पुण्यवर्धनं राजानं सवशं नीत्वा त्रैलोक्यविजयी भवेत्। इदं हि परमं गोप्यं देयं भक्तियुताय च न देयं भक्तिहीनाय दत्त्वा स निरयं व्रजेत्। नामानि सर्वाण्यपवर्गदानि रूपाणि विश्वानि च यस्य सन्ति कर्माणि दैवैरपि दुर्घटानि तं मारुतिं सप्तमुखं प्रपद्ये। इति श्री अथर्वणरहस्ये सप्तमुखी हनुमत्कवचं सम्पूर्णम्।